ല ഗുരു ഭഗവന്നമസ്തീ നാരായണീയം ദശകം അൻപത് വൽസാസുരന്റെയും ഭഗാസുരന്റെയും വധം തരളമധു വൃന്ദേ വൃന്ദവനോഹരെ പശു പശിശുഭിസാദം വൽസാണു दरसहो देव श्रीमन् विचेदित दारयन् गवळमुरलीवेत्रम् नेत्राभिरामतनुद्युदिः विहिद जगती रक्षम् लक्ष्मीकराम्बुजलालितम् ददति चरणध्वम् वृन्दावने त्वयि पावने కిమివన బబౌ సంబత్ సంబూరిదం తరువల్లరి సరిల ధరణి గోత్ర క్షేత్రాదిగం కమలాపతే విలసదులపే కాందారాందే సమీరణ సీదలే విపులయమునా తీరే गोवर्दनाचलमूर्दसू ललितमुरलीनादः सञ्जारयङ्गलु वासगम् क्वजन दिवसे दैत्यम् पल्सा कृदिम् त्वमुदैच्छ दाः रबस विलोकयन् किमपि वलितस्कन्दम् रन्ध्रप्रदीचमुदीचिदम् तमदचरणे बिभ्रद्विभ्रामयन्मुहुरच्चकैः कुहजन महावृक्षे शिक्षेविद क्षद जीवितम् निपतदि महादैत्ये जात्यादुरात्मनि तत्क्षणम् निबदनछवक्षुण्ण चोणीरुह चदकानने दिवि परिमिलद्वृन्दाः वृन्दारकाः कुसुमोत्करैः शिरसि भवदो हर्षाद् वषन्दि नाम तदा हरे सुरपिलतमा मूर्धन्यूर्धम् कुसुमावली निबदधि तवेत्युक्तः बालैः सखैलमुदैरयः झटिति दनुजक्षेपेणोऽर्धम् गदस्तरुमण्डलाद् कुसुमनिकरः सोऽयम् नूनम् समेदि शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तवनतनया पादः దుదయ చలిదగరుదం ప్రేక్షమాసుర్భకం గలు వి విస్మృత చిరిదరేదే కైలాసశైల పర పిబది సలిలం గోబవ్రాదే బిద్రుద సకిల నిగలగ్ని स किल निगिलन्नग्निप्रख्यम् पुनर्द्रुद उद्दमन् दलयितु महात् त्रोट्याः कोट्या तदाशु भवान् दिभो गलजनविदाचुञ्जुः चञ्जू प्रगृह्य दधारतम् सपति सकचाम् सन्द्रष्टुम् वामृताम् खलु पूदनाम् अनुज अगमप्यग्रे गत्वा प्रदीचिदुमेव वा शमननिलयम् यादे तस्मिन् बगे सुमनो गणे किरदि सुमनो वृन्दम् वृन्दावनात् गृहमयदाः ललितमुरलीनादम् दूरानि शम्यवदूचनैः त्वरिदम् उपगम्याराद् आरूढ मोदमुदीचिदः जनित जननी नन्दानन्दः समीरण मन्दिर शौरे दूरीकुरुष्व ममामया सर्वत्र गोविन्द नाम सङ्कीर्तनम् गोविन्दा, गोविन्दा। ारायणा अखिलगुरो भगवन्नमस्ते हरे कृष्णा उर्वायुरप्पा नारायणा नारायणा नारायणा